वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणास्थ हरियाणा संस्कृत विद्यापीठ बघोलायां सहायक आचार्य रूपेण व्याकरण विभागे कार्यं करोमि। अद्य भवतां कृते परमलघुमंजूषायां पंचमः पाठः भवति शक्ति नियामकाः संयोगादयः लक्षणा स्वरूपं च इति पाठ्यांशस्य नाम। तत्र मुख्यांशाः भवन्ति शक्ति नियामकाः संयोग विप्रयोगादयः लक्षणा स्वरूपं, लक्षणायाः प्राथमिकाः भेदाः तत्र उक्ताः, गौणी शुद्धा अजहल लक्षणा जहल लक्षणा इत्यादि रीत्या। ततः लक्षणायाः निमित्तानि, लक्षणा बीजं तात्पर्यानुपपत्ति वा अन्वयानुपपत्तिर्वा इति। ततः प्रसंगात् जहद जहल लक्षणा इति वेदांतिनां मते स्वीक्रियते। एते सर्वेपि अत्र पाठ्यांशे मुख्याः अंशाः भवन्ति। एतत् सर्वम् अधिकृत्य अद्य भवतां कृते अध्यापयिष्यामि। पूर्वस्मिन् पाठे भवद्भिः अपभ्रंशेषु शक्तिरस्ति न वा, तत्र वैयाकरणानां मते अपभ्रंशेषु अपि शक्तिः वर्तते। नैयायिकानां मते तु शक्तिभ्रमाद् साधुशब्दस्मरणद्वारा वा बोधः भवति। ततः शक्तेः सामान्येन पूर्वं प्रतिपादितत्वात् विशेष जिज्ञासायां तस्य त्रयः भेदाः, रूढिः, योगः, योगरूढिश्च इति तेषाम् उदाहरणानि इत्येते अंशाः अधिगताः। तत्र प्रतिपादिता या त्रिविधा शक्तिः सा क्वचित् तात्पर्यग्राहकवशात् यदा नानार्थान् बोधयति तदा सा संयोगादि तात्पर्यग्राहकैः एकस्मिन् अर्थे नियम्यते, निश्चयीक्रियते। ते च संयोगादयः वाक्यपदीये वर्णिताः। एतदुत्तरं शक्तिविषयं समाप्य वृत्तेः द्वितीयो भेदो भवति लक्षणाख्यः भेदः। तस्याः केचन भेदाः अत्र निरूपयिष्यन्ते। अनया रीत्या अस्मिन् पाठे मुख्याः प्रतिपाद्यमानाः अंशाः भवन्ति शब्द बोध्यार्थस्य अनिश्चये सति संयोगादिभिः तत्र अर्थः निश्चीयते इति तेषाम् अर्थनिश्चायकानां सोदाहरणं वर्णनं, लक्षणा स्वरूपं तद्भेदाश्च। उपर्युक्तरीत्या प्रतिपादिता या त्रिविधा शक्तिः सा क्वचित् तात्पर्यग्राहकवशात् केवलं रूढ्यर्थस्य केवल योगार्थस्य च बोधिका भवति। एवं रीत्या यदा नानार्थान् बोधयति तदा सा संयोगादि तात्पर्यग्राहकैः अस्य पदस्य अस्मिन् अर्थे शक्तिः नियता सत्सु नानार्थेषु इत्येतदर्थ निश्चायकाः भवन्ति ये तैः संयोगादिभिः नियम्यते सा शक्तिः। के ते संयोगादयः इति जिज्ञासायां वाक्यपदीये प्रतिपादितान् संयोगादीन् प्रदर्शयितुं भर्तृहरि कारिकाः उद्धरति ग्रंथकारः। तदित्थं संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थप्रकरणं लिंगं शब्दस्य अन्यस्य सन्निधिः सामर्थ्यम् औचिती देशः कालो व्यक्तिस्वरादयः शब्दार्थस्य नवच्छेदे विशेष स्मृतिहेतवः इति। इत्यस्यां कारिकायां संयोगादयः वर्णिताः। तथा ही संयोगः, विप्रयोगः, साहचर्यं, विरोधिता, अर्थः, प्रकरणं, लिंगं, शब्दस्य अन्यस्य सन्निधिः, सामर्थ्यं, औचिति, देशः, कालः, व्यक्तिः, स्वरादयश्च शब्दार्थस्य अनवच्छेदे नाम शब्दबोध्यार्थस्य अनिश्चये विशेष स्मृति हेतवः विशेषः विवक्षितः यः अर्थः तस्य स्मृतेः नाम ज्ञानस्य कारणानि भवन्ति इति कारिकायाः अर्थः।
एतेषां सोदाहरणं विवरणम् इत्थं क्रियते। तत्र प्रथमं भवति संयोगः। प्रथमः भवति संयोगः। संयोगो नाम प्रसिद्धसम्बन्धः। अस्य उदाहरणं दत्तमस्ति तत्र सवत्सा धेनुरिति। सवत्सा वत्ससहिता, धेनुः नाम नवप्रसूता गौः। अत्र केवलः धेनुशब्दः नवप्रसूत गोमहिषी स्त्र्यादिवाचकः हैमकोशे प्रसिद्धः। तस्य अनेकार्थस्य वत्सशब्देन गवि वाचकत्वं नियम्यते। यदा तु नवप्रसूता गौः इति प्रसिद्ध एव गवि धेनुशब्दः इत्युच्यते तदा सशंखचक्रो हरिः इति उदाहरणान्तरं बोध्यम्। तत्र हि हरिशब्दस्य विष्णौ, सिंहे, रवौ, भेके इत्यादि रीत्या 14 अर्थेषु विद्यमानत्वात् शंखचक्रपदेन नाम शंखचक्र संयोगेन स्वत्वादि संबंधस्य तत्र बोधकत्वात् विष्णावेव शक्तिः नियम्यते। एवं विप्रयोगो नाम विश्लेषः। अस्य उदाहरणम् अवत्सा धेनुः। अत्रापि वत्स विश्लेषेण वत्सपदेन गवि शक्तिः नियम्यते धेनुपदस्य। अथवा पूर्वोक्तरीत्या विप्रतिपत्तिः भवतामत्र उदाहरणे तर्हि तदा अशंखचक्रो हरिः इति उदाहरणान्तरमपि स्वीकर्तुं शक्यते। तत्रापि अशंखचक्रः इति पदसान्निध्यात् तत्रापि हरिः इति ज्ञातुं शक्यते। साहचर्यं नाम सादृश्यं। तृतीयः साहचर्यम् इति। साहचर्यं नाम सादृश्यं सदृशयोरेव सह प्रयोग इति नियमात्। अस्य उदाहरणं भवति रामलक्ष्मणौ इति। अत्र हि लक्ष्मण साहचर्येण दाशरथौ एव रामपदस्य शक्तिः नियम्यते। तत्र राम इति जामदग्न्य बलरामादिषु नानार्थेषु वाचकं भवति राम इति पदं। ततः तान् अर्थान् व्यावर्त्य दाशरथिः इत्यस्मिन् अर्थे लक्ष्मणपदसाहचर्या तत्र शक्तिः नियम्यते। ततः भवति विरोधिता। विरोधिता नाम विरोधः, अर्थात् मैत्र्यभावः सह अनवस्थानं च। अस्य उदाहरणम् उक्तमस्ति रामार्जुनगतिस्तयोः इति। अत्र रामार्जुनयोरिव तयोः गतिरिति कस्यचित् उपमायां सदृशलक्षणायाः विरोधात् भार्गव कार्तवीर्ययोरेव बोधः। अर्जुन विरोधितत्वात् रामो भार्गव एव न तु दाशरथ्यादिः। तद्वध्यत्वाच्च अर्जुनः कार्तवीर्य एव न तु पाण्डवादिः इति अत्र निश्चयः क्रियते। तद्वत् तयोः योद्धोः या गतिः दशा तत्सादृश्यवर्णनाय उदाहरणमिदं तत्र उपमायाः उदाहरणम् अत्र उक्तमस्ति। इतः परमायाति अर्थः इति। अर्थो नाम प्रयोजनम्। एतदुदाहरणम् अंजलिना जुहोति, अंजलिना सूर्यमुपतिष्ठते इत्यादि। अत्र वाक्ययोः जुहोत्यादि पदार्थवशात् अंजलिपदस्य तत्तदाकार अंजलिपरत्वम्। आद्ये नाम अंजलिना जुहोति इत्यादि स्थले होमकरणतारूप सामर्थ्यवशात् वर्तुलगर्त रूपांजल्यर्थे नियमनम् इति। द्वितीये तु उपस्थान रूप सामर्थ्यवशात् अंजलिपदस्य तद्रूपेण करतलान्त्य संयोजनं यथांजलिर्भवेत् इत्यर्थे नियमनम् इति अर्थस्य विवरणं जातम्। ततः भवति प्रकरणम्। प्रकरणं तु बुद्धिस्तत्त्वम् इति। यथा सैन्धवमानय इत्यादौ सैन्धवपदस्य लवणे अश्वे च शक्तत्वेपि भोजनप्रकरणवशात् लवणस्य यात्रारूपप्रकरणवशात् अश्वस्य च बोधः भवति। यतः यदि कश्चित् भोजनार्थम् उपविष्टः तस्मिन् समये सैन्धवमानय इति यदि सः प्रयुङ्क्ते तदानीं लवणस्य तस्य अपेक्षा वर्तते इति ज्ञातव्यं प्रकरणात्। यदा तु सः गमनोद्युक्तः
तदानीं यात्रा रूप प्रकरणवशात् अश्वस्य तत्र बोधः कर्तव्यः। तस्मात् इदं सर्वं तावत् प्रकरणं तावत् बुद्धिस्तत्त्वं भवति। तत्र वक्तृ बोद्धृ बुद्धिस्तत्त्वम् इति तात्पर्यम्। अर्थः प्रकरणं लिङ्गम्। अधुना लिङ्गम् इति अस्य उदाहरणम् अर्थश्च उच्यते। लिङ्गम् इत्युक्ते व्यावर्तक धर्म विशेषः। यथा अक्ताः शर्करा उपदधाति इति वाक्यमस्ति। तत्र अक्ताः शर्कराः उपदधाति इत्यादौ तेजो वैघृतम् इति घृतरूप स्तुतिरूपाल्लिङ्गात् अक्ताः इत्यस्य घृतसाधनक अंजनपरत्वं स्वीक्रियते। अक्ताः इत्यस्य लिप्ताः इत्यर्थः। लेपस्तु येन केनापि भवति, परन्तु तेजो वै घृतम् इति घृतगुण प्रशंसन परकात् लिङ्गात् अक्ताः इति घृतेन अक्ताः इत्यर्थे नियमनमत्र क्रियते। शब्दस्य अन्यस्य सन्निधिः नाम अन्यस्य शब्दस्य सन्निधिः इत्यस्य अर्थः भवति स्वेतरस्य एकार्थबोधकस्य पदस्य सान्निध्यात् समभिव्याहारात् अर्थनियमनम्। यदा एकेन शब्देन साकम् अपरः शब्दः सहोच्चारितः समभिव्याहृतः तदानीं तत्पदसान्निध्यवशात् तत्र अर्थनियमनं क्रियते। यथा रामो जामदग्न्यः इति उदाहरणमत्र बोध्यम्। रामो जामदग्न्यः इत्यत्र जामदग्न्य पदसन्निधानात् रामः परशुरामः इति स्वीक्रियते। कुतः इत्युक्तौ जमदग्नि सुतत्वेन तस्य प्रसिद्धत्वात् नात्र दाशरथ्यादीनां ग्रहणं भवति। ततः परमायाति सामर्थ्यम्। सामर्थ्यं नाम कारणता। यथा लोके व्यवहारः दृश्यते अभिरूपतराय कन्या देया, अभिरूपतराय कन्या देया इति इत्यस्मिन् उदाहरणे अभिरूपतराय नाम सर्वतोभावेन योग्याय इत्यर्थः। अभिरूप शब्दनिष्ठ सामर्थ्यवशात् प्रतीयते इदम्। यद्यपि अभिरूप शब्दः कमनीय योग्य अनुकूलादिषु नानार्थेषु वर्तते, तथापि प्रकृते तु अभिरूप पदनिष्ठ कन्यादान योग्यत्व सामर्थ्यवशात् तस्य वाचकत्वम् अभिरूपतरे अर्थे नियम्यते। कुतः कन्यादानकरणत्वस्य तत्रैव सत्वात्। यदि सः सर्वात्मना योग्यः तदानीमेव तस्मै कन्या प्रदेया। अभिरूप अपेक्षया तरप् इत्यनेन तत्र उत्कर्षः बोध्यते। अनन्तरं भवति सामर्थ्यम् औचिति। औचिति नाम औचित्यं, तस्य अर्थः योग्यता इति। तत्र यः अर्थः उक्तः योग्यता तस्य एकेन श्लोकेन उदाहरणत्वेन सह संगृह्णाति। एवञ्च कारिकया अत्र योग्यतायाः उदाहरणानि संगृहीतानि वर्तन्ते। अयं प्रसिद्धः श्लोकः यश्च निम्बं परशुना यश्चैनं मधुसर्पिषा यश्चैनं गन्ध्यमाल्याद्यैः सर्वस्य कटुरेव सः इत्यादौ परशुना इत्यस्य छेदनार्थत्वम्। अस्य आदौ संग्रहेणार्थं कथयामि। यश्च नाम यः कश्चित् निम्बं निम्बवृक्षं परशुना छिनत्ति, अपरः कश्चित् मधुसर्पिषा सेचनं करोति, अभिषिञ्चति इत्यर्थः। अन्यः कश्चित् गन्धमाल्याद्यैः पूजनं करोति, परन्तु सर्वस्यापि सः कटुरेव भवति। कस्यापि सः मधुरः कदापि नैव भवति। तत्र एकत्रैव परशुना छिनत्ति इत्यत्रैव क्रियाप्रयोगः दृश्यते। अन्यत्र तावत् नास्ति, तत्सर्वम् ऊह्यं। तत् कथम् इत्यस्यैव नाम योग्यतया तत्सर्वम् ऊह्यं भवति इति अत्र निर्दिशति। यथा परशुना इत्यस्य छेदनार्थत्वं, मधुसर्पिषा इत्यस्य सेचनार्थत्वं, गन्धमाल्याद्यैः इत्यस्य पूजनार्थत्वम् इति अत्र योग्यतया ऊह्यम्। अयमत्र भावः परशोः छेदने एव, मधुसर्पिषोः सेचने एव, गन्धमाल्यादीनां पूजने एव योग्यता अस्ति इति परशुना छिनत्ति,
मधुसर्पिभ्याम् अभिषिञ्चति गन्धमाल्याद्यैश्च पूजयति इति औचित्यात्र बोधः जायते। ततः भवति सामर्थ्यम् औचिति देशः इति। देशः देशो नाम ग्रामादि स्थानं। यथा भात्यत्र परमेश्वरः इति वाक्यं केनचित् प्रयुज्यते चेत् राजधानी रूप देशात् परमेश्वर पदं तत्र राजबोधकम्। परमेश्वर पदं नानार्थकं वर्तते। यद्यपि ईश्वरे राजनी सामर्थ्यवती जने च प्रसिद्धः, किन्तु राजधानी रूप देश बलात् तदन्वयाय राजनी निर्धार्यते। इतः परम् आयाति कालः। सामर्थ्यम् औचिति देश कालो व्यक्ति स्वरादयः तत्र कालस्य वर्णनं क्रियते। कालः इत्युक्ते दिवसादि समयः। चित्र भानुर्भाति इत्यादौ रात्रौ अग्नौ दिवा सूर्ये अर्थस्य नियमनं शक्ति नियमनं क्रियते। चित्रभानुर्विरोचनः चित्रभानुर्विभावसुः इत्यमरकोशात् चित्रभानुपदं यद्यपि अग्निसूर्य उभयशक्तं तथापि रात्रिरूपकालादग्नेर्बोधकं दिवारूपकालज्ञानात् तु सूर्यस्य बोधकं भवति इति कालोपि शक्ति निर्धारणे हेतुः। अनन्तरं कालो व्यक्तिः। व्यक्तिः नाम लिंगम। यथा मित्रो भाति मित्रं भाति इत्यादौ आदौ पुंसिः विद्यमानत्वात् सूर्यस्य अन्ते तावत् क्लीबे विद्यमानत्वात् सुहृदः बोधकः भवति मित्रपदम्। एतत् सर्वं कथं ज्ञायते? लिंगेन। अनन्तरं स्वरादयः इति अन्तिमः हेतुः तत्र उक्तः। तत्र आदिपदेन किम् इति तदपि कथयिष्यामि। तत्र स्वरः इत्युक्ते उदात्तादिस्वरः यः प्रसिद्धः। तैः उदात्तादिस्वरैः स्थूलप्रशतिम् अनड्वाहिम् आलभेत। स्थूलप्रशतिम् आग्निम् अनड्वाहिम् आलभेत इत्यादौ तत्पुरुष बहुव्रीह्यर्थ निर्णयः। इत्युक्ते किमत्र स्थूलप्रशति इत्यस्मिन् पदे तत्पुरुषो वा बहुव्रीहिर्वा इति निर्णयः कर्तव्यः। तदानीं स्वरः तत्र नियामकः भवति। यद्यत्र तत्पुरुषः स्थूलाचासौ प्रशति इति तत्पुरुषः तदानीम् अन्तोदात्तस्वरः भवेत् समासस्य इति सूत्रेण। स्थूलानि प्रशन्ति यस्याः इति बहुव्रीहिः अत्र स्वीक्रियते चेत् तत्र नियामकं भवति बहुव्रीह्यो प्रकृत्या पूर्वपदमिति सूत्रेण पूर्वपद प्रकृतिस्वरः। सिद्धान्ते अत्र बहुव्रीहिरेव स्वीक्रियते इति महाभाष्येपि तत्र वर्णितमस्ति। तत्र असन्देह इति प्रयोजननिरूपणवेलायाम् इदमेव उदाहरणं भाष्यकारैः तत्र प्रस्तुतं। स्थूलप्रशतिम् आग्निम् अनड्वाहिम् आलभेत इति। एवञ्च स्थूलाचासौ प्रशति इति तत्पुरुषः स्थूलानि प्रशन्ति यस्याः इति बहुव्रीहिर्वा इति अनयोः अर्थविवेकनिर्णयः पूर्वपदप्रकृतिस्वरेण बहुव्रीहिः इति निश्चीयते। अनन्तरं कालो व्यक्ति स्वरादयः इत्युक्तं। स्वरादयः तत्र आदिपदेन किं ग्राह्यम्? आदिशब्दो विपठितः। तत्र आदिपदेन षत्व सत्व नत्व वक्तृबोद्धव्य वैशिष्ट्य प्रतिभादि सहकारादिभिरपि क्वचिदर्थनिर्णयः इति तात्पर्यम् आदिपदस्य इति। एतावता वृत्तेः त्रिषु भेदेषु प्रथमस्य शक्तेः तत्सम्बद्धस्य च सर्वस्यापि विषयस्य प्रतिपादनानन्तरं ग्रन्थकारः वृत्तेः द्वितीयभेदस्य लक्षणायाः तत्सम्बद्धविषयाणां च लक्षणाख्य प्रकरणे प्रतिपादयितुं प्रकरणारम्भं करोति। तत्र प्रकरणारम्भे का नाम लक्षणेति प्रश्नं मनसि निधाय तार्किकमतं प्रथमतः अनुवदति। अधुना लक्षणविषये वयं ज्ञास्यामः। यतोहि शक्तिविषयकः सर्वोऽपि विचारः समाप्तः। अधुना लक्षणायाः स्वरूपं किं, तस्याः भेदाः एतत् सर्वम् अस्मिन् प्रकरणे निरूप्यमाणमस्ति। ततः प्रथमं तार्किकमतं स्वशक्यसम्बन्धो लक्षणा इति तार्किकैः उच्यते। स्वस्य नाम स्वस्य शक्यस्य सम्बन्धः सैव लक्षणा इति। नाम स्वस्य नाम स्वसम्बन्धस्य
शक्यस्य नाम शक्त्युपस्थापितार्थस्य यः संबंधः सैव लक्षणा इति। तेन शक्यार्थ संबद्धत्वं लक्षणायाः स्वरूपम् इति आयातम्। शक्तं पदं स्वशब्देन अत्र ग्राह्यम्। एवञ्च स्वस्य नाम पदस्य शक्यस्य शक्त्युपस्थापितार्थस्य संबंधः सामीप्यादि यथा योग्य संबंधः तत्र तत्र स एव लक्षणा इति। यदा तु शक्य संबंधः इति केषाञ्चन मतं भवति, स्वशक्य संबंध इत्यपेक्षया शक्य संबंध इति मात्रं कथयन्ति, तदपि प्रसंगादुच्यते, अग्रे आयास्यति इदं ग्रन्थे एव मूले। यदा तु शक्य संबंधः लक्षण इति उच्यते तदा शक्त्युपस्थापितार्थस्य यः संबंधः सामीप्यादिः तस्य लाक्षणिकेन सह इति बोध्यम्। शक्य परंपरा संबंधो लक्षणा इति तात्पर्यं तस्य वचनस्य। तत्र एकत्र अस्य लक्षणस्य समन्वयं पश्यामः। गंगायां घोषः इति प्रसिद्धम् उदाहरणम् असकृत् अस्माभिः श्रूयते। लक्षणायाः किम् उदाहरणम् इति पृष्टे सर्वैः गंगायां घोषः इति असकृत् उच्यमानं भवति। तत्र समन्वयं पश्यामः। स्वं नाम गंगापदं, शक्तं पदमित्युक्तं खलु। स्वम् इति पदेन शक्तमिति पदं ग्राह्यं, तस्मात् अत्र प्रकृते स्वं नाम गंगापदं, तस्य यः शक्यार्थः नाम शक्त्या उपस्थितः अर्थः प्रवाहरूपार्थः, तेन सह यः सामीप्याख्यः संबंधः तीरस्य इति गंगापदेन तीरे लक्षणा क्रियते, तेन प्रतिपादितः अर्थः लक्ष्यार्थः तीररूपार्थः इति। अनया रीत्या तार्किकमते लक्षणायाः स्वरूपं किम् इति सूचयित्वा इति प्रतिपाद्य ग्रन्थकारः अधुना प्राथमिकभेदं तत्र उपस्थापयति। प्राथमिकौ द्वौ भेदौ लक्षणायाः, गौणी शुद्धा च। तदेव कथयति सा पूर्वोक्ता लक्षणा द्विविधा गौणी शुद्धा च। तत्र आद्या भवति स्वनिरूपित सादृश्याधिकरणत्व संबंधेन शक्य संबंध्यर्थ प्रतिपादिका गौणी। तत्र गौण्याः लक्षणम् उक्तमस्ति इदं किं तत् स्वनिरूपित सादृश्याधिकरणत्व संबंधेन शक्य संबंध्यर्थ प्रतिपादिका गौणी। अस्य विवरणमित्थं स्वनिरूपित सादृश्याधिकरणत्व संबंधेन स्वं लाक्षणिकत्वेन अभिमतं पदं, तेन निरूपितं निर्दिष्टं यत् सादृश्याधिकरणत्वं नाम सादृश्यस्य गुणसाम्यस्य यद् अधिकरणत्वम् आधारत्वं तस्य संबंधः तेन स्वनिरूपित सादृश्याधिकरणत्व संबंधेन इत्यस्य अर्थः। शक्य संबंध्यर्थ प्रतिपादिका इत्यस्य अर्थः शक्य संबंधी वाच्यार्थ संबद्धः यः अर्थः तस्य प्रतिपादिका बोधयित्री गौणाख्या वृत्तिः भवति। यथा सिंहो माणवकः, अत्रोदाहरणे सिंहपदस्य शक्यार्थः मृगेन्द्रः, स्वपदेन सिंहपदमेव अत्र अभिप्रेतं। सिंहे ये हि शौर्यादि गुणाः तत्सदृशा एव शौर्यादि गुणाः माणवकेऽपि, तत्सादृश्यं तत्र वर्तते। अतः सादृश्याधिकरणत्वम् इत्यादि रीत्या अत्र व्याख्यायते। अतो अत्र माणवके सिंहनिरूपित सादृश्यमस्ति, तत्सादृश्याधिकरणं माणवकः। अतः एतादृश सादृश्याधिकरणत्वरूप संबंधेन माणवकस्य अर्थबोधो लक्षणया एव भवति। सैषा गुणसादृश्य आश्रितत्वेन गौणी इति उच्यते। द्वितीया भवति शुद्धा, तस्याः लक्षणं तदतिरिक्त संबंधेन शक्य संबंध्यर्थ प्रतिपादिका शुद्धा। इत्थं तत्र समन्वयः तदतिरिक्त संबंधेन, तस्मात् तदतिरिक्त नाम पूर्वोक्तं तत्र ग्राह्यं। यतो हि सर्वनाम्नां पूर्वपरामर्शः इति उत्सर्गतः नियमः वर्तते। सर्वनाम शब्दानाम् उत्सर्गतः पूर्वपरामर्शः प्रसिद्धपरामर्शः इति। तत्र अत्र तावत् तत्शब्देन पूर्वोक्तं नाम तस्मात् सादृश्यादतिरिक्तः यः संबंधः, तत्र सादृश्याधिकरणत्वेन इत्युक्तं ततः भिन्नम् अत्र स्वीक्रियते। एवञ्च तस्मात् सादृश्यात् अतिरिक्तः यः संबंधः सामीप्यादिः तेन शक्य संबंध्यर्थ प्रतिपादिका, शक्य संबंधी वाच्य संबद्धः यः अर्थः तस्य प्रतिपादिका शुद्धा इति शुद्धाख्या वृत्तिरिति। शुद्धायां कार्यकारणभावादि संबंधः अपेक्षितः भवति।
यथा आयुर्घृतम् इत्यत्र घृतस्य आयुर्वृद्धिकारणत्वेन कार्यकारणभावसम्बन्धमाश्रित्य घृतशब्दः तत्सम्बद्धायुषं लक्षणया बोधयति। ततः कथयति ग्रन्थकारः अनया रीत्या गौणी शुद्धा इति द्वौ भेदौ प्रदर्शितौ, ततः प्रकारान्तरेणापि सा द्विविधा भवति, अजहत् स्वार्था जहत् स्वार्था च। तत्र अजहत् स्वार्था नाम का इत्युक्ते स्वार्थ संवलित परार्थाभिधायिका अजहत् स्वार्था। न जहति पदानि स्वार्थं यस्यां सा अजहत् स्वार्था इति प्रसिद्धं तत्र लक्षणं निरुच्यते। जहति इति शत्रुप्रत्ययान्तं तिङन्तमिति न भ्रमितव्यं भवद्भिः। न जहति पदानि स्वार्थं यस्यां सा अजहत् स्वार्था, अमुमेव अर्थं परिष्कृत्य सः एवं कथयति स्वार्थ संवलित परार्थाभिधायिका अजहत् स्वार्था। उक्तार्थस्य अभिप्रायः एवं स्वार्थेन स्वशक्यार्थेन संवलितः मिश्रितः यः परार्थः नाम अन्यपदार्थः तस्य अभिधायिका बोधयित्री अजहत् स्वार्था इति। यथा छत्रिणो यान्ति कुन्तान् प्रवेशय यष्टिः प्रवेशय काकेभ्यो दधि रक्षताम् इत्यादीनि उदाहरणानि अत्र भवन्ति। तत्र छत्रिणो यान्ति इत्यत्र छत्रीसहितसेनायाः बोधः, यद्यपि तत्र छत्रिणः अच्छत्रिणश्च युगपद् गच्छन्ति, किन्तु समूहे छत्रिणः अधिकाः सन्ति, अतः तदर्थबोधनाय अत्र लक्षणा स्वीक्रियते। एवमेव कुन्तान् प्रवेशय इत्यत्र कुन्तास्त्रसहित पुरुषस्य बोधः। अस्मिन् वाक्ये अचेतन पदार्थस्य कुन्तस्य प्रवेशन असंभवात् कुन्तास्त्रसहित पुरुषान् प्रवेशय इति बोधनाय लक्षणा अंगीकृता। तृतीयं भवति उदाहरणं यष्टिः प्रवेशय इत्यत्र यष्टिसहित पुरुषस्य बोधः। अत्रापि वाक्ये पूर्ववत् यष्टिसहितस्य पुरुषस्य प्रवेशने तात्पर्यम्। काकेभ्यो दधि रक्षताम् इत्यत्र तु काकसहित सर्वदध्युपघातकस्य च बोधः भवतु इति एतदर्थम् अत्र लक्षणा। अत्र न केवलं काकेभ्यः रक्षणम्, अपितु काकेन सह ये दध्युपघातकाः बिडालादयः तेषां समेषामपि अत्र बोधनाय लक्षणावृत्तिः स्वीकृता वर्तते। पूर्वोक्त लक्षणस्य एकत्र समन्वयं पश्यामः। स्वार्थेन नाम स्वशक्यार्थेन छत्री पदस्य यः शक्यार्थः छत्रवान् पुरुषः तेन संवलितः मिश्रितः यः परार्थः अन्य पदार्थः अछत्री रूपार्थः तस्याभिधायिका बोधयित्री इत्यनया रीत्या अन्यत्रापि बोध्यम्। प्रकारान्तरेण यौ द्वौ भेदौ उक्तौ तत्र अजहत् स्वार्थ इति प्रथमस्य निरूपणं कृतं, द्वितीयः भेदः भवति जहत् स्वार्था। जहति पदानि स्वार्थं यस्यां सा जहत् स्वार्था लक्षणा इत्यर्थस्यैव परिष्कृतं रूपं ग्रन्थकारेण प्रस्तुतं लक्षणत्वेन स्वार्थ परित्यागेन इतरार्थाभिधायिका जहत् स्वार्था। पदानि स्वार्थं जहति इति अन्यार्थं बोधयन्ति च। एवञ्च स्वार्थस्य नाम स्वशक्यार्थस्य परित्यागः नाम उपेक्षा त्यजनम् इत्यर्थः। तेन इतरस्य अपरस्य परन्तु संबद्धार्थस्य सर्वात्मना इतरः न संबद्धार्थः तस्य संबद्धार्थस्य अभिधायिका बोधिका भवति जहत् स्वार्था वृत्तिः। तदेव स्वार्थ परित्यागेन इतरार्थाभिधायिका इत्युक्तम्। तत्परित्यागश्च शक्यार्थस्य लक्ष्यार्थान्वयिना अनन्वयित्वं द्वयोः क्रियायाम् एकत्र अन्वयाभावः इत्यर्थः। अतएव गां वाहीकं पाठय इत्यादि स्थले गोसदृश लक्षणायामपि न गोः तदन्वयी पाठन क्रियायाम् अन्वयः अपितु वाहीकस्यैव इत्यनया रीत्या लक्षणायाः आदौ द्वौ भेदौ ततः पुनः द्वौ भेदौ इति भेदचतुष्टयं निरूपितं। ततः लक्षणायाः निमित्तानि कानि इति अधुना उच्यन्ते। तत्र एका कारिका वर्तते,
तात्स्थ्यात् तथैव ताद्धर्म्यात् तत्सामीप्यात् तथैव च तत्साहचर्यात् तादर्थ्यात् ज्ञेया वैलक्षणा बुधैः इति अनया कारिकया लक्षणा तास्थ्यादि निमित्तका भवति इति वर्ण्यते। तास्थ्यादि निमित्ते सत्यैव लक्षणा भवति नान्यथा इति तात्पर्यबोधिका कारिकेयम्। कारिकायां तत्पदेन सर्वत्र शक्यार्थस्य ग्रहणं कर्तव्यं। तत्र एकैकस्याः उदाहरणसहितं विवरणं। तास्थ्यात् तत्र शक्यार्थे तिष्ठति इति तत्स्थः तस्य भावः तास्थ्यं तस्मात् निमित्तात् लक्षणा भवति इति योज्यम्। यथा मञ्चाः हसन्ति, ग्रामः पलायितः इत्यादि स्थलेषु शक्यार्थस्य मञ्चस्य अचेतनत्वेन हसनक्रियासंभवात् ग्रामशब्दार्थस्य अचेतनत्वात् पलायनक्रियाकर्तृत्वासंभवात् लक्षणया क्रमशः मंचस्थः पुरुषः ग्रामस्थाः ये पुरुषाः ते बोध्यन्ते इति तास्थ्यात् इत्यस्य उदाहरणम्। ताद्धर्म्यात् इति द्वितीयं निमित्तं ताद्धर्म्यात् तस्य शक्यार्थस्य धर्म इव धर्मः यस्य तद्धर्मस्य भावः ताद्धर्म्यं तस्मात् निमित्तात् लक्षणा इति पूर्ववत् योज्यम्। यथा सिंहो माणवकः गौर्वाहीकः इत्यादि। अत्र यः सिंहः सः न माणवकः, यस्तु माणवकः सः सिंहः नास्ति। अतः माणवकेन सिंहपदशक्यार्थस्य वन्यजीवविशेषस्य अन्वयाभावेन सिंहपदस्य तत्सहजातशौर्यादिगुणे अर्थे लक्षणा येन शौर्यादिगुणविशिष्टस्य माणवकस्य बोधः भवति। एवमेव वाहीकेन सह गोपदशक्यार्थस्य अन्वयाभावेन गोपदस्य तत्सहजात जाड्याद्यवगुणे अर्थे लक्षणा तेन जाड्याद्यवगुणविशिष्टस्य वाहीकस्य बोधः। तृतीयं निमित्तं तत्सामीप्यात् तस्य शक्यार्थस्य सामीप्यं नैकट्यं तस्मान् निमित्तादिति यथा गंगायां घोषः इत्यादि। अत्र गंगापद शक्यार्थ प्रवाहे घोषपदवाच्यस्य आभीरपल्लीरूपस्य असंभवात् वाक्ये तस्य अन्वय असंभवेन तत्समीपवर्तिनि तटे लक्षणा तत्सामीप्यात् इत्यस्य उदाहरणम्। ततः तत्साहचर्यात् इति निमित्तं तस्य शक्यार्थस्य साहचर्यं सहस्थितिः तस्मान् निमित्तात् लक्षणा। यथा यष्टिः प्रवेशय। अत्र यष्टिपदशक्यार्थदण्डस्य प्रवेशनकार्यासंभवेन वाक्ये अन्वयाभावात् तत्साहचर्येण तद्धारिपुरुषे लक्षणा क्रियते। अन्तिमं निमित्तं भवति तादर्थ्यात् तस्य शक्यार्थस्य अर्थः प्रयोजनं तदर्थः तस्य भावः तादर्थ्यं तस्मात् तस्मै इदं तदर्थं तस्य भावः तादर्थ्यम् इति वा निमित्तं भवति लक्षणायाः। यथा इन्द्रार्थः स्थूणा इन्द्रः इत्यादि। अत्र स्थूणपदशक्यार्थस्य स्तंभस्य इन्द्रपदेन सहान्वयाभावात् तादर्थ्यात् तन्निमित्तके अर्थे लक्षणा। इत्येतावता लक्षणायाः निमित्तानि कानि इति प्रतिपाद्य लक्षणायां किं बीजम् इति अधुना निरूप्यते। तत्र प्रथमं मतं भवति अन्वय अनुपपत्ति प्रतिसन्धानं लक्षणा बीजम्। नाम अन्वयस्य वाक्ये शक्यार्थोपयुक्तायाः अनुपपत्तिः असंगतिः तस्याः प्रतिसन्धानं नाम विचारः इति तदेव लक्षणायाः बीजम्। यदा वाक्ये शक्यार्थो हि नान्वयं लभते तदैव लक्षणा विषयः उदेति इति भावः। यथा गंगायां घोष इत्यत्र गंगापदस्य प्रवाहरूप शक्यार्थो घोषेण नान्वयं लभते। प्रवाहे घोषस्य कथमपि असंभवात् तेन अत्र लक्षणा स्वीकारात् गंगापदात् तत्समीपवर्ती तटबोधः। परन्तु अन्वयानुपपत्तेः कथंचित् परिहारात् पक्षे अस्मिन् काचित् न्यूनता वर्तते। सा न्यूनता का इति अनुपदमेव वक्ष्यामि। ग्रन्थकारेण तत्र उक्तं तत्र न्यूनतायाः कारणात् तल्लक्षणा बीजं भवितुं नार्हति। अतः द्वितीयं सिद्धान्तपक्षं कथयति ग्रन्थकारः वस्तुतस्तु तात्पर्यानुपपत्तिप्रतिसन्धानमेव तद्बीजम्। इत्युक्ते तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणायाः बीजम् इत्येव स्वीकार्यम्। अन्यथा कः दोषः इत्युक्तौ गंगायां घोष इत्यादौ घोषादिपदे एव मकरादि लक्षणापत्तिः तावतापि अन्वयानुपपत्ति परिहारः कर्तुं शक्यते। द्वितीय दोषः उक्तः गंगायां पापी गच्छति। गंगायां पापी गच्छति इत्यादौ गंगापदस्य नरके लक्षणापत्ति
च स्यात्। अस्य अयं भावः। तात्पर्यस्य वक्तुराशयस्य अनुपपत्तिः असंगतिः तस्याः प्रतिसन्धानं विचार एव लक्षणाबीजम्। यद्येवं न स्वीक्रियेत तर्हि गंगापदस्य प्रवाहरूपार्थस्य घोषपदे अन्वय अनुपपत्तौ घोषपदे एव मकरार्थे लक्षणा संभवति। यतोहि घोषपदे मकरलक्षणायामपि अन्वयोपपत्ति परिहारस्तु भवत्येव। प्रवाहे मकरस्य संभवात्, प्रवाहे घोषः न भवति चेत् मकरस्तु संभवति। अतः घोषपदे एव कुतो न लक्षणा इति एकः दोषः। तथा परन्तु कथंचित् अनया रीत्या अन्वय अनुपपत्तिः परिहृता चेदपि यत्प्रयोजनमादाय लक्षणा अस्माभिः समुपास्यते अत्र, तर्हि सत्यपि वाचके शब्दे तत्तु न संसूचितं भवति। यतोहि अत्र प्रयोजनं शैत्यपावनत्वादि प्रतीतिः सामीप्यम् इत्यादि स्थले गंगापद नाम गंगापदस्य यदा तीरे लक्षणा इति क्रियते चेत्, परन्तु तत्तु न सिद्ध्यति। एवञ्च घोषपदे मकरलक्षणा अपि सामीप्यसम्बन्धेन एव भवति इति हेतोः अयमेकः दोषः अन्वयानुपपत्ति प्रतिसन्धाने। द्वितीयः दोषः गंगायां पापी गच्छति इत्यादौ अपि अन्वयोपपत्ति परिहारः कर्तुं शक्यः। गंगापदस्य नरके लक्षणया भवितुमर्हति। अतः अन्वयानुपपत्ति प्रतिसन्धानं न लक्षणा बीजम्। तर्हि किम् एते दोषाः तात्पर्यानुपपत्ति पक्षे न भवन्ति वा इत्युक्ते न भवन्ति। यतः अस्माकं मते पापीपदस्य भूतपूर्व पापावच्छिन्न लक्षकत्वे नाम येन पूर्वं पापमाचरितं तादृश अवच्छिन्ने तद्विशिष्टे व्यक्तौ लक्षणा जने लक्षणा क्रियते इति न दोषः। किंच नक्षत्रं दृष्ट्वा वाचं विसृजेत् इत्यत्र नक्षत्रदर्शनस्य सर्वथा असंभवाभावात् अन्वयानुपपत्तिः तत्रापि नास्ति। कुतः इत्युक्तौ कदाचित् दिवसकालेपि नक्षत्रदर्शनं संभवति। अतः तात्पर्यानुपपत्त्या एव तत्र लक्षणा संभवति इति तदेव लक्षणायाः बीजम् इति अत्र केचित् एवं कथयन्ति। सर्वत्र तात्पर्यानुपपत्तिः न संभवति। यथा आयुर्वै घृतम् इत्यादौ अन्वयानुपपत्तिमात्रेणापि लक्षणायाः संभवः वर्तते। अतः अन्वयानुपपत्तिरपि लक्षणाबीजमस्तु इति तेषां मतं। परन्तु लक्षणायां बीजद्वयस्य स्वीकारः गौरवास्पदं भवति। तस्मात् एकेनैव यदा तात्पर्यानुपपत्तिरूपकेन अनुगमकेन लक्षणाबीजं संभवति तर्हि द्वितीयस्य स्वीकारे गौरवं भवति। तस्मात् अस्माभिः तन्मतं त्यज्यते। समानानुगमकात् तात्पर्यानुपपत्तिरूपकं लक्षणाबीजम् इति स्वीक्रियते। अधुना प्रसंगात् लक्षणायाः निमित्तानि लक्षणायाः बीजं किम् एतत् सर्वं तु निरूपितं। प्रसंगात् ग्रन्थकारः किं करोति, जहद जहल लक्षणा इति काचित् प्राचीनैः स्वीक्रियते तन्मतम् अधुना उद्धरति। तत्र विशिष्टार्थबोधक शब्दस्य पदार्थेकदेशे लक्षणायां जहद जहल लक्षण इति व्यवहरन्ति वृद्धाः। वाच्यार्थे किंचिदंश त्यागः कञ्चिदंश परिग्रहश्च। अत्र ग्रामैकदेशे पटैकदेशे च दग्धे ग्रामो दग्धः पटो दग्धः इति व्यवहारः। एवमेव तत्त्वमसि इत्यत्र महावाक्ये सर्वज्ञत्व अल्पज्ञत्वयोः त्यागः शुद्धचैतन्ययोः अभेदान्वयः। इदं प्राचीनानां विशिष्य वेदान्तिनां मतमत्र अनुद्यते। तेषाम् अयम् अभिप्रायः तत्त्वमसि इति महावाक्ये तत्पदवाच्य सर्वज्ञत्व विशिष्ट चैतन्यांश त्वंपदवाच्य अल्पज्ञत्व विशिष्ट चैतन्यांशयोः एकः विशिष्टार्थः बोध्यः। तदर्थं तयोः एकदेशस्य सर्वज्ञत्व अल्पज्ञत्वांशस्य त्यागे शुद्ध चैतन्योर्ग्रहणे एकदेशे चैतन्यांशे लक्षणया उभयोः अभेदान्वयेन जीव ब्रह्मणोरैक्यं प्रतिपादयन्ति लक्षणां स्वीकृत्य एते वेदान्तिनः। एवमेव ग्रामैकदेशे पटैकदेशे च दग्धे ग्रामो दग्धः पटो दग्धः इति व्यवहारोऽपि अग्निना दग्धस्य भागस्य ग्रहणम् अवशिष्टस्य भागस्य त्यागः इत्यनया रीत्या ग्रामो दग्धः इत्यादौ लक्षणाम् उपपादयन्ति। इयमेव भागलक्षणा इत्यपि उच्यते वेदान्तिभिः। इत्थम् एतावता प्रबन्धेन प्रसंगसंगत्या
प्राचीनमतप्रतिपादनपरतया जहदजहल्लक्षणाख्यभेदनिरूपणेन समाप्तोऽयं पाठः। इदानीम् अध्यापितस्य सर्वस्यापि पाठ्यांशस्य सारः उच्यते। तेन भवतां विषयस्य दृढीकरणं भविष्यति। पाठारम्भे अस्माभिः प्रतिपादितमासीत् यत् क्वचित् शक्त्या नानार्थानाम् उपस्थित्या कथमोऽर्थः स्वीकार्यः इति प्रश्ने संयोगादयः शक्तेः नियामकाः भवन्ति। के ते संयोगादयः? संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थप्रकरणं लिंगं शब्दस्य अन्यस्य सन्निधिः सामर्थ्यम् औचितीदेशः कालो व्यक्ति स्वरादयः शब्दार्थस्य अनवच्छेदे विशेष स्मृति हेतवः इत्युक्तम्। एते संयोगादयः नानार्थस्थलेषु अस्य शब्दस्य अस्मिन्नर्थे शक्तिरिति नियमयन्ति। तत्र सवत्सा धेनुः इत्यादि रीत्या प्रत्येकम् उदाहरणानि दर्शितानि। ततः वृत्तेः द्वितीयो भेदो भवति लक्षणा इति। तत्र शक्य संबंधो लक्षणा इति लक्षणा स्वरूपमुक्त्वा तस्याः प्राथमिकः भेदः गौणी शुद्धा च इति द्विविधः भेदः। ततः प्रकारान्तरेण पुनः अजहल्लक्षणा जहल्लक्षणा इति अपरोऽपि भेदः तत्र सूचितः। एतत् सर्वं निरूप्य तास्थ्यात् तथैव ताद्धर्म्यात् इत्यादि कारिकया लक्षणायाः निमित्तानि यानि आश्रित्य लक्षणा प्रवर्तते तानि सूचितानि। तत्र प्रत्येकमपि उदाहरणमपि उक्तं, समन्वयश्च कृतः अस्माभिः। तदुत्तरं लक्षणा स्वीकारे बीजं किम् इति प्रतिपादितं। तत्र अन्वयानुपपत्तिप्रतिसन्धानं लक्षणा बीजमिति केषाञ्चन मतम् आदौ अनूदितम्। अनूद्य तद् गंगायां घोषः इत्यत्र घोषपदस्य मकरेपि लक्षणा स्यात् इति कृत्वा एवमेव गंगायां पापी गच्छति इत्यादि स्थलेषु गंगापदस्य नरके लक्षणा भवेदिति एतादृश आपत्तिं स्वीकृत्य अन्वयानुपपत्तिप्रतिसन्धानं न बीजं लक्षणायाः इत्युक्त्वा तात्पर्यानुपपत्तिप्रतिसन्धानमेव लक्षणा बीजम् इति सिद्धान्तत्वेन उक्तम्। अन्ते प्रसंगात् जहद जहद लक्षणाख्यः कश्चन भेदः यः प्राचीनैः वेदान्तिभिश्च स्वीक्रियते तत्त्वमसि इति महावाक्यस्थले तस्य निरूपणं कृतं। तत्र सर्वज्ञत्व अल्पज्ञत्व इति कश्चन अंशः वर्तते, तस्य परित्यागः क्रियते। शुद्धचैतन्ययोः तावत् अभेदान्वयं कृत्वा तस्य परिग्रहः क्रियते। अनया रीत्या भागांशस्य त्यागेन भागलक्षणा इत्यपि अस्याः लक्षणायाः नाम जहदजहल्लक्षणायाः। अनया रीत्या अयं सर्वोऽपि विषयः संगृहीतः, भवद्भिः सम्यक् गृहीतः, एवञ्च समाप्तः अयं पाठः। शुभं भवतु।